श्री हरे नमः त्वामेकदा गुरुमरुत्पुरनाथ वोढुं गाढाधिरूढगरिमाणमपारयन्ति मातालिधाय शयने किमिदं बतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्का तावद्विदूरमुपकर्णित घोरघोषव्याजुम्भि पांसुपटली परिपूरिताशः वात्या वपुः सकिल दैत्यवरस्त्रिणावर्ताख्यो जहारजनमानसहारिणम् त्वाम् उद्धाम पांसुतिमिराहत दृष्टिपाते दृष्टुम् किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशं रुरोद तावत् सदानववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमाप तदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णनवशाद् उपगम्य गेहम् क्रन्दत्सुनन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्वखिल मुक्तिकरं मुमुक्षुः त्वय्य प्रमुञ्चति पपात वियत् प्रदेशात् रोदाकुलास्तदनुगोपगणा बहिष्ठपाषाण पृष्ठभुवि देहमतिस्थविष्ठम् प्रैक्षन्त हन्त निपतन्त ममुष्य वक्षस्य क्षीणमेव च भवन्तमलं हसन्तम् ग्रावप्रपात परिपिष्ट गरिष्ठ देह भ्रष्टासु दुष्टदनुजोपरि दृष्टहासम् आघ्नानमम्बुजकरेण भवन्तमेत्य गोपाददुर्गिरिवरादिवनीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दन् नन्दादिगोप परिरब्ध विचुम्बिताङ्गम् आदातु काम परिशङ्कित गोपनारी हस्ताम्बुज प्रपतितम् प्रणुमो भवन्तम् भूयोऽपि किं नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात्सुतम् नः इत्यादि मातरपितृप्रमुखैस्तदानीम् सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकम् दनुजमेव मयि प्रधून्वन् वातोद्भवान् मम गदान् किमु नोऽधुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनम् मुहुरर्थये त्वाम् गोपिका जीवनस्मरणम् गोविन्दा गोविन्दा